इस बाधा नाशक धन वर्षा हनुमान मंत्र के प्रभाव से करोड़ों का धन दौलत रुपया पैसा आपके पास रोज आएगा, क्योंकि आज का यह मंत्र अतुलित बलधामम और वात पुत्राभ्यां हनुमान जी की वह अखंड ऊर्जा है जो आपके आर्थिक विपत्ति को इस प्रकार विलीन कर देगा कि करोड़ों का धन दौलत आपको रोज प्राप्त होगा। इसके लिए आपको इस मंत्र पाठ की ध्वनि को श्रवण करना है। शास्त्रों में हनुमान जी को अखिल क्लेश प्रशमनाय यानी समस्त दुखों को शांत करने वाला कहा गया है। भक्तों, यह मंत्र सीधे आपकी आर्थिक बाधा और रुकावटों पर प्रहार करके पल भर में विलीन करने का दैवीय विधान देता है। यह शक्ति आपके घर में कई प्रकार की संपत्ति को प्रवेश कराती है। इस मंत्र की सबसे बड़ी विशेषता यह है कि यह जीवन काल में एक बार के श्रवण मात्र से भी विजय, सुख और सफलता को आपके जीवन में स्थापित करने की क्षमता रखता है। इसलिए इस अद्वितीय साधना को अपने जीवन में कम से कम एक बार जरूर अपनाइए। इसे पूर्ण ज्ञान और सकारात्मक कर्म के साथ ग्रहण कीजिए और इस मंत्र पाठ को संख्या के अनुसार पूरा 108 बार सुनकर अनुभव कीजिए कि कैसे आपका जीवन करोड़ों के धन और स्थायी सफलता से भर जाता है। सच्चे मन और पूरी श्रद्धा से पूरा श्रवण करें। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम्। उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम्। उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम। प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितम्। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकम मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हं श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयम सौख्यम सफलम च मम जीवने स्थापितम स्थापितम समस्त मनोरथ सिद्धये कपीश ऐश्वर्यम मम हृदये धारय धारय स्वाहा। ॐ हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रतिहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षण मात्रेण विलियम विलियम बहुधा संपत्तिम सर्वदा मम वित्त भवनम प्रवेशय प्रवेशय इदानीं सर्व कुशलम शोकम मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयम लाभम पुण्यम च प्रत्यहम उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ओम हम श्रीम क्लीम अतुलित बलधामम वात पुत्राभ्याम महायोगीभ्याम अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधा च क्षणमात्रेण विलियम विलियम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय अपरिमेयं लाभं पुण्यं च प्रत्यहम्। उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं। समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयम विलयम बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्व कुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम्। उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। ॐ हम श्रीं क्लीं अतुलित बलधामं वातपुत्राभ्यां महायोगिभ्यां अखिल कलेश प्रशमनाय अनंत कोटि द्रव्य प्रत्यहम प्रदायक मम आर्थिक विपत्त्यः बाधाः च क्षणमात्रेण विलयं विलयं बहुधा संपत्तिं सर्वदा मम वित्त भवनं प्रवेशय प्रवेशय। इदानीं सर्वकुशलं शोकं मम कर्म क्षेत्रात् अपोहय अपोहय। अपरिमेयं लाभं पुण्यं च प्रत्यहम् उत्सृज्य उत्सृज्य विजयं सौख्यं सफलं च मम जीवने स्थापितम् स्थापितं समस्त मनोरथ सिद्धये कपीश ऐश्वर्यं मम हृदये धारय धारय स्वाहा। अगर यह मंत्र आपको प्रभावी लगा हो तो इस मंत्र को लाइक शेयर करें और अगर आप इस दरबार में पहली बार पधारे हैं तो इस चैनल को सब्सक्राइब करके दरबार की घंटी जरूर बजाएं और सदा हनुमान जी के अक्षय आशीर्वाद से जुड़े रहें। धैर्य और हनुमान जी पर विश्वास रखें, आपका जीवन हमेशा खुशहाल रहेगा भक्तों।